श्री विजयोर्भवते ध्रुवानि धर्मधर्ममा श्रुते सकल कल्याणं भाजनं यत्र जायते पुरुषस्तवयं नित्यं व्रजामि शरणामरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां वृद्धिस्थो भगवान् मङ्गलाकं लाभस्तेषां जयस्तेषां कृतस्तेषां परावः तदेव शिष्ठाभ्यां नमः श्री सीतारामाभ्यां नमः द्वितीयवराब्दे श्वेतवराहकल्पे वैवस्वतावनवन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोहदक्षिणदिग्भागे श्रीरङ्गस्योत्तरदेशे कृष्णागोदावर्योर्मध्यदेशे समस्तदेवता ब्राह्मणा भगवत्सन्निधौ अस्मिन्वर्तमाना विवाहारिका चान्द्रमानेन शुभकृतनाम संवत्सरे उत्तरायणे वसन्तऋतौ चैत्रमासे शुक्लपक्षे एकादश्यायां वासरावासस्तु भौमवासरे शुभवासरे शुभयोग शुभकरणे गुण विशेषविशिष्टायां शुभातिथौ सुश्री यजमाने यजमान सगोत्रोद्भवस्या वेङ्कटाकरुणाश्रीनिधो जन्मक्षवस्यात् नामक्षवस्यात् जन्मांशवस्यात् नामंशद्फलवेदवस्यात् श्री आञ्जनेय स्वामितमाञ्जनेय स्वाम रातत्काल अभिषेकाञ्जकस्य श्री यजमाने यजमान सगोत्रोद्भवस्यात् तीनवाचल कोटिमास स्वामिकार्ति भरतमाजवस्यात् स्यादां कुम्भानां कास्वद गोत्रोद्भवस्यात् चिन्भास्यं शरण्याति तन्वी नामे स्यात् स्यादां कुम्भानां अस्य श्री यजमाने यजमान सगोत्रोद्भवस्या भारद्वाज गोत्रोद्भवस्या मुरली प्रसाद नामयस्य रघुनाथ प्रदीपस्य विश्वदेव नामस्य स्यादां कुम्भानां विष्णवे नमः मधुसूदनाय वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकरधराय नमः प्रद्युम्नाय नमः अनुरुद्धाय नमः पुरुषोत्तमलोकाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः वेदवां श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमः श्रीकृष्णसेन देवनां नमः नानाय परिमलपुष्पानुपयावदिव्येन अनागन्धाक्षे सुमनोहरमानदेवानां धूपोऽयं प्रदे गुह्यतां श्री विश्वक्सेन देवताभ्यो नमः धूमाग्रावयां दीपन्द्रस्यां धूपदीपान्तरं नैवेद्यमरिः ॐ भूर्भुवस्सरः ॐ मध्ये मध्ये उदकमानत्मयामि हस्तो प्रक्षालयामि पादौ प्रक्षालयामि श्री विश्वक्सेन देवताभ्यो नमः नैवेद्यान्तरं कर्पूर मङ्गलनीराञ्जनदीपोमणि ॐ हिरण्यवात्मधोपूर्णं मदव्योसानीति एकदा ब्रह्मणः उपहारते जमानायुष्ये दोदधाति साम्राज्यस्य देव्याचनो प्रिये लक्ष्मीराष्ट्रश्रिया मा परिपालय श्री विश्वक्सेन देवताभ्यो नमः रामेष्टः फल्गुणसखः पिङ्गाक्षो अमितविक्रमः उदरिक्रमणश्चैव शीताशोक विनाशकः लक्ष्मण प्राणधाता च दशग्रीवच्छ दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः पापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजये भवेतु पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखं वन्दे वाल्मीकिकोकिलं वाल्मीकिर्मुनिसिंहस्य कवितावनचारिणः श्री आञ्जनेय स्वामी आवाहयामि आसनं पादयो वाद्यो अक्षयो अर्जुन मुखे आर्पयामि उपयामि स्नानम् आपो युक्ताभ्यो भवः साधकोऽस्ति ददातुनः महेरणाय विक्षते
स्वच्छिद्रेण पवित्रेण वसुसूर्य रश्मिभिः मधुवातारुदयते मधुक्षरन्ति सिन्धवः माद्वीर्नन्तोषधि मधुमत्पार्थिवकं रजः मधुजौरस्तु न पितः मधुमान्नो वनस्पतिः माद्भीर्घावो भवन्तु नः स्वार्वस्य दिव्याय जन्मने स्वाहेतुनाम्ने या फलानिर्या फलायाच्च पुष्पिणिः बृहस्पस्तालो मुञ्चन्त गुम्मसः हरिः ॐ यस्ते एवन्यो विदद्वज्रसायकसः ओजपुष्यति विश्वमानुषग साक्ष्यावरा समारन्त्वया युजा सहस्कृतेन सहसा सहस्वरा मञ्जुरिन्द्रो मञ्जुरे वासुदेवो मञ्जुर्होता वरुणो ख्यातवेदाः मञ्जुं विष ईरते मानुषेर्ख्यापाहिनो मन्यो तपसा सजोषाः अवाघं स्वन्नपरेतो अस्मिनवक्रतवादविषस्यापचेदः तन्त्वा मन्योऽग्रतोर्धिराहं स्वातनूर्फला ध्येययामेः हृदभोध्यापहे अभिप्रेहि रक्षणतो भवामि धावृत्राणि जङ्गनाभूरि भूमिते दर्णवद्धो अग्रमुभावुभांशु प्रथमापि भाव त्वयामन्यो सरजमानुजस्तोर्षमाण दिग्मेशवाजुधा संशेषान अभिप्रयन्तु नरो अग्निरूप अग्निरिवमन्यो सेनाउताहेति अत्वायां शत्रुविभाजस्य वेदाम् झोमिमानो सहस्य अभिमातिमस्मे रुजन्मुणा ब्रह्मणा उग्रन्ते वाजोनन्वारुद्रेव सेवसन्न यशयेकधत्वम् अकृतुक्तया झावयं जुमन्तद्घोषं विजयाय कृण्महे विशेष कृतेन्द्रा ब्रवोऽस्माकं मन्यो अधिवाव्रियन्ते नाम सुपुरे सामेच्छेदि गुरुहुदा संसृधे संसृष्टं धनमुभयं समागत्यं दत्तां शत्रव परानि पनीरयन्तामरिः ॐ यस्ते मन्योऽपि तत्त्वध्यसायकसः ओजमुच्यते विश्वमानुषग साक्ष्यावधा समारन्त्वया युजा सहस्कृतेन सहसा सहस्वदा मन्युरिन्द्रो मन्युरे वासुदेवो मन्युर्होता वरुणो जातवेदाः मन्युं विषकीलते मानुषेर्ह्यापाहिनो मन्यो तपसा सजोषाः अवाघ स्वन्नपरेतो अस्मिनवक्रत्वादविषस्याप्रचेदः तन्त्वा मन्योऽग्रतोर्ज्याहं स्वातनूर्फला ध्येययामिः हृदभोध्यामहे अभिप्रेहि दक्षिणतो भवामि धावृत्राणि जङ्गनाभूरि भूमिते धर्णमध्वो अग्रमुभावुभांशु प्रथमापि भाव त्वयामन्यो सरजमारुजस्तोर्षमाण दिग्मेशवायुधा संशेषान अभिप्रयन्तु नरो अग्निरूप अग्निरिवमन्यो स्वेनावृताहेति हत्वाय शत्रुविभाजस्य वेदाम् झोमिमानो सहस्य अभिमातिमस्मे रुजन्मुणा ब्रह्मणा उग्रन्ते वाजोनन्वारुद्धेव सेवसन्न यशयेकधत्वम् अकृतुक्तया झावयं जुमन्तद्घोषं विजयाय कृण्महे विशेष कृतेन्द्रा ब्रवोऽस्माकं मन्यो अधिवाव्रियन्ते नाम सुहरी सावेच्छेदि पुरोहुता संसृजे संसृष्टं धनमुभयं समाकृत्यं दत्तां शत्र
साक्ष्यावधा समारन्त्वया युजा सहस्कृतेन सहसा सहस्वदा मन्युरिन्द्रो मन्युरेवासुदेवो मन्युर्होता वरुणो जातवेदाः मन्युं विष ईनते मानुषेर्ध्यावाहिनो मन्यो तपसा सजोषाः अभागस्वन्नवरेतो अस्मिनवक्रत्वादविषस्याप्रचेदः तन्त्वा मन्यो क्रतोर्जिलाहं स्वातनोत्फलां ध्येययामिः अजन्ते रोदभोध्यापहे अभिप्रेहि रक्षणतो भवामे नावृत्राण्यङ्गनाभूरि युहोमिते धरणमध्वो अग्रमुभामुभांशो प्रथमापि भावां त्वया मन्यो सरजमानुजस्तोर्जमाणा दिग्मेन वायुधा संशीलाना अभिप्रयन्तु नरो अग्निरूपा अग्निरिवमन्यो स्वेनावताहेति हत्वाय शत्रुविभाजस्य वेधा क्षोमिमानो सहस्यं युवातिवस्मे प्रजन्मुणा प्रमृणा उग्रन्ते पाजोनन्वा रुद्रे वसी वसन्न यत एकदत्वम् अकृतुक्तया जावयं जुवन्तद्घोषं व्ययाय कृण्महे विशेष कृतेन्द्र ब्रवोऽस्माकं मन्यो अधिवाम्रियन्ते नाम समुने सावेक्षेरि पुरोहुता संस्कृते संसृष्टं धनमुभयं समागत्यं दत्तां शत्रव परायवनीरयन्तामलिः ॐ अरपुरुषो वै नारायणो कामयता प्रजा सृजेयेति नारायणप्रणो ध्यायते मनः सर्वेन्द्रियाणि च तं वायुर्ज्योतिरावः पृथिवी विश्वस्य धारिणी नारायण ब्रह्मा ध्यायते नारायणेन्द्रो ध्यायते नारायण प्रजापतयः प्रजायन्ते नारायण द्वादिशादिक्षः रुद्रावसः सर्वाणि चन्द्रागुंसि नारायण समुत्पद्यन्ते नारायण प्रवर्तन्ते नारायण प्रलीयन्ते ॐ धनिच्छो नारायणः ब्रह्मा नारायणः शिवक्ष नारायणः शक्रक्ष नारायणः ध्यावा पृथिव्यौ च नारायणः कालक्ष नारायणः दिशक्ष नारायणः ऊर्ध्वक्ष नारायणः अधक्ष नारायणः अन्तर्बहिश्च नारायणः नारायणये वेदकं सर्वं यद्भूतं यच्छवज्ञो निष्कलङ्को निरञ्जनो निर्विकल्पो निराक्षता शुद्धदेव एको नारायणः न द्वितीयोऽस्ति क्वचित् य एवं वेद स विष्णे भवति ओमित्यग्रे व्याहरेत् न वैति पश्यात् नारायणेत्युपदिष्टात् ओमित्येकाक्षरं न वैति द्वै अक्षरे नारायणेति पञ्चाक्षराणि एतद्वै नारायण षष्ठाक्षरं पदमध्यैते अनाप्रभुव सर्वमायुरैति विङ्गते प्राजापक्ष्यं राजसौगोपक्ष्यं ततो मृतत्वमस्तुते प्रत्यगानन्दब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तानेकधा योगी जन्मसंसारबन्धनात् नमो नारायणेति मन्वैकुण्ठभुवनलोकं गमिष्यति तैतं परमं पुण्डरीकं विज्ञानगणं तस्मात् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनम् हरिः ॐ तच्छन्द्यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु विपदे
दुष्पदे ओम शांति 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 सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभौमं विश्वतो वृत्वान् अर्च्यतिष्ठदशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्छभव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहते एतावानस्य महिमा अतोऽध्यायागुह्य पुरुषः पादोऽस्या विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्ववावृतयत्पुरुषः पादोऽस्येभवात् पुनः ततो विश्वं विक्रामतु साशनानशने अभि तस्माद् विराट जायत विराजो अधिपुरुषः स जातोऽक्षरिष्यता पश्याद्भू विमतो पुरः यत्पुरुषेण अविशा देवा यज्ञमतन्वता वसन्तो अस्यासीदाख्यं ग्रीष्मयुद्धम शरद्रविः सप्तास्यासन्त्वरितयः त्रिसप्तसमितकृतः देवायज्ञं तन्वाना अवत्नन् पुरुषं पशुं तद्यज्ञं बलिहि प्रोक्षन् पुरुषं ध्यातमग्रतः तेन देवा यजन्त साध्यार्थयच्छये तस्माद्यज्ञात् सर्वभूतः वचस्सामानि यज्ञे पुष्यति विश्वमानुषगं साक्ष्यावधा समानन्त्वया युधा सहस्कृतेन सहसा सहस्रदा मन्युरिन्द्रो मन्युहे वासुदेवो मन्युर्होता वर्णो जातवेदाः मन्युं विष ईलते मानुषेभ्यः पाहिनो मन्यो तपसा सजोषाः अभाग स्वर्णपरेतो अस्मिनोत्कृतवादविषस्या प्रचेदः तन्त्वा मन्यो अग्रतूर्चिणाहं स्वातनूर्फला देययामीः रोदावोऽध्यापहे अभिप्रेहि दक्षिणतो भवामेधा वृत्तानि जङ्गलाभोरि भूमिदे धर्णमध्वो अग्रमुभावुभांस्तु प्रथमापि भावां त्वयामन्यो सरजमानुजस्त्वर्षमाण दिग्मेशवायुधा संशिशान अभिप्रयन्तु नरो अग्निरूपा अग्निरिवमन्यो स्वेनावतायेति हस्ताय शत्रुविभाजस्य मेधा जोमिमानो सहस्य अभिमातिमस्मि प्रजन्मुणा प्रंहृणा उग्रन्ते वाजो अन्वारुद्रेवसी वसन्न इष एकदत्वम् अकृतृप्तया युजावयं जुवन्तद्घोषं जयाय कृण्महे विशेष कृतेन्द्र ब्रह्मोऽस्माकं मन्यो अधिमाप्रियन्ते नाम सहरि सामेच्छेदे पुरोहुता संसृष्टं कनमुभयं समादित्यं दत्तां शत्रव परादिवनीलयन्तामरिः ॐ हरिः ॐ सहनावतु सहनो भुनक्तु सह वीर्यं करवावहि तेजस्वी नावधीतमस्तु मा विद्वस्यावहि ॐ शान्ति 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 शन्नो विश्वस्यं वरुणः शन्नो भवत् पर्यमां शन्न इन्द्रो बृहस्पतिः शन्नो विष्णु रुक्रमः नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासीत् त्वमेव प्रत्यक्षं ब्रह्म वादिष्यामि कृतं वदिष्यामि
प्रदानवामुं अशोकावनिकाक्षेत्रानवामुं सर्वमाया विभञ्जनानवामुं सर्वबन्ध विमुक्ते नमालक्षो विध्वंसकारगानवामुं परविद्या परिहारानवामुं परसौर्या विनाशनानवामुं परमन्द्र निरागत्येनवा परेन्द्र प्रभेदगानवामुं सर्वग्रह विनाशनानवामुं भीमसेन सहायकृतानवामुं सर्वदुःखनानवामुं सर्वलोक चारिणेनवामुं मनोजवानवामुं पारिजात द्रुपामूल सर्वमन्त्रात्मकानवामुं कपीश्वरानवामुं सर्वरोगहरानवामुं प्रभवेनवामुं बलसिद्धिकरानवामुं सर्वविद्या सम्प्रपदकान् कविसेनानायकानवामुं भविष्यद्रानवामुं कुमार ब्रह्मचारिणेनवा रत्नाकुण्डलधीक्तुरेनवामुं चञ्चलध्वार सन्नद्धमालम्भमान शिखोद्गलानवामुं गन्धर्वविद्यातत्त्वज्ञानानवां बलपराक्रमानवामुं काराग्रहविमुक्तेनवां शृङ्खलाभृतमोदगानं सागरोत्तगानवामुं प्राज्ञानवां रामदूतां प्रतापदेनवामुं वानरानवामुं केसरी सुधानवामुं अञ्जनागर्भसम्भूतानवामुं भारार्क सदृश्यासनानवां लक्ष्मण प्राणधात्रेनवावज्रगाया नमः ज्युतेनवां चिरञ्जीविनेनवामुं रामभक्तानवामुं दैत्याकार विगतानुक्षन्द्रेनवामुं कालनाभानवामुं पञ्चवक्रानवः तवसेनवामुं लङ्किणी भञ्जनानवामुं शिविका प्राणवल्लङ्का प्रविधगां सुग्रीव सचीवानवां धराधरानवामुं शूरानवामुं दैत्य कुलान्तकमणीकृतमार्थान्तमण्डलानवामुं विजितेन्द्रियानवामुं महारावण मर्दनानवामुं स्फटिकाभानुवाक्तीशानवामुं नवव्याकृति पण्डितानवामुं चतुर्भावधीरभाङ्गवेनवामुं महात्मनेनवामुं भक्तवत्सलां सञ्जीवनगास्त्रेनवामुं सुजीवेनवा वाग्दीशानवामुं द्रवतानवामुं कारणीमे प्रमदनानवामहि मर्कटमर्कटावधान्तानवामुं शान्तानवामुं प्रसन्नात्मनेनवामुं शतकण्ठवधामकवियोगिनेनवामुं रामकथा लोलानवां सीतान्वेषण पण्डिता पूर्वै आचार्यै संपन्दायनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वसंभवं विश्वं नारायणं देवमक्षरं परमं पदम्
प्रतीकाशकं हृदयं स्यात्लोकम् अथो निद्रामितस्यान्तेनाभ्यापरिष्टते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततकं शिलाभिस्तुलं भक्त्याकोशसन्निभो तस्यान्ते सुतिरकं सोक्तं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वास्यर्विश्वतो मुखः सोऽग्रमुख्यवदन्तिष्ठनाहारवचनकविः ध्येयगोर्ध्वदध्यायैरस्मयस्तस्य सन्ततः सन्तावेति सन्देहमापादनमस्तगतः तस्य मध्ये वन्यसिकाणियोद्धमावस्थितः नीलदोजमध्यस्वादिशल्लेखे भास्वरः नीवालशोकमस्तन्मे वेदाभात् सत्यरूपमा तस्याधिकाया मध्ये परमात्मावस्थितः स ब्रह्मसदेवहस्तेन्द्रसोत्तरपरमस्वराट् राजाधिराजाय प्रसैकसाहिने नमो वयं वै श्रवणाय कुर्महे तवे कामाय मुख्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्त्वं नमः अन्तस्य विभूते गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं हत्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुत्वं ब्रह्मत्वं प्रजापते त्वं ददावापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् दाशरथाय विद्महे श्रीरामवल्लभाय धीमहि तन्नो रामचन्द्रस्वामी प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महीषां गोब्राह्मणेभ्यः सुमतिलोकाः समस्ताः सुखिनो भवन्तु ॐ तत्सत् श्रीरामार्पणमस्तु हरिः ॐ यो वेदालो सप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरस्य यत्परस्य कपीश्वरः భాగ్యనగరంలో ఆంజనేయ స్వామి దేవాలయాల్లో సుప్రసిద్ధమైనటువంటిది వివేకనగర ఆంజనేయ స్వామి దేవస్థానం. ఈ దేవస్థానంలో స్వామివారు స్వయంగా సుమారు 120 సంవత్సరాల క్రితం వెలిశాడు. ఈ స్వామివారు భక్తులు కోరినటువంటి కోరికలని కూడా నెరవేరుస్తూ దినదినం భక్తులందరూ కూడా అభివృద్ధి పథంలో తీసుకెళ్తున్నాడు. ఈ దేవాలయం చాలా పురాతనమైంది కాబట్టి ఈ మధ్యలే పునర్నిర్మాణం జరిగి ప్రతిష్టా కార్యక్రమం జరిగింది. ఈ దేవాలయంలో భవానీ శంకర వారు, పార్వతీదేవి, నవగ్రహాలు, దత్తసాయి, అనేకమైనటువంటి ఉపదేవాలయాలు చాలా ఉన్నాయి. స్వామివారికి సింధూరాభిషేకం చేసేటువంటి సమయంలో నిజరూప దర్శనం అవుతుంది. మిగతా సమయంలో స్వామివారి రచిత కవచంతో దర్శనమిస్తాడు. ఈ స్వామివారికి 41 రోజులు మండల పూజ చేసుకొని 108 ప్రదక్షిణాలు చేసుకున్నట్లయితే విశేషమైనటువంటి వారి కోరినటువంటి కోరికలని కూడా స్వామివారు ప్రసాదిస్తున్నారు. ఈ స్వామివారిని ఉదయం 5 గంటలకు చూసినట్లయితే చాలా అద్భుతమైనటువంటి తేజవంతమైనటువంటి మూర్తి కనిపిస్తాడు. ఈ స్వామివారికి సింధూర అభిషేకం అంటే మహాప్రీతి. ఆకుపూజలు, వడమాళ్ళు విపరీతంగా జరుగుతుంటాయి. ఈ ఆలయానికి భక్తులు తండోపతండాలుగా వచ్చేసి స్వామివారి అనుగ్రహానికి పాత్రలవుతున్నారు. ఈ దేవాలయంలో శ్రీరామ నవరాత్రోత్సవాలు అద్భుతంగా జరుగుతాయి. ఇక్కడ శ్రీరామనవమి రోజున సుమారు 3000 మందికి అన్నదానం కూడా జరుగుతుంది. స్వామివారికి లక్షపత్ర పూజలు, ధనుర్మాస పూజలు, ఇటువంటి కార్యక్రమాలు చాలా అద్భుతంగా జరుగుతున్నాయి. భక్తులందరూ కూడా
వారి వారి కోరికలను స్వామివారికి వినవించుకుంటూ వారి యొక్క ఫలితాలు పొందేసి దేశ విదేశాలు కూడా వెళుతుంటారు. స్వామివారికి దేశ విశేషాల్లో కూడా అనేకమైనటువంటి భక్తులు ఉన్నారు. ఆన్లైన్లో కూడా స్వామివారికి కానుక సొమ్ము చెల్లిస్తూ ఉంటారు. ఈ విధంగా దేవాలయం దినదినం పురోభివృద్ధి అయ్యి చాలా అద్భుతంగా కొనసాగుతుంది. ఈ స్వామివారిని కొలిచినట్టయితే వారి యొక్క కోరికలని కూడా నెరవేరి వారి సంతానం కానీ, ఉద్యోగాలు కానీ, ధనకనక వస్తువాహనాలు కానీ, న్యాయబద్ధమైన కోరికలని కూడా నెరవేరుస్తూ ప్రజల యొక్క భక్తుల యొక్క మనోభిష్టాలను నెరవేరుస్తూ స్వామివారు ఉన్నారు. ఈ స్వామివారు దర్శించుకున్నట్టయితే మహాపాపహరణం. ఈ స్వామివారి అద్భుతమైనటువంటి లీలలు ఎన్నో ఉన్నాయి. అవి చెప్పుకుంటూ పోతే సాధ్యం కాదు, చాలా ఉన్నాయి. మా అనుభవంలో కూడా విపరీతమైనటువంటి అనుభవాలు ఉన్నాయి. ఈ స్వామివారు సింధూరాభిషేకంతో పూజ చేసినప్పుడు వాళ్ళ తేజవంతమైనటువంటి రూపాన్ని భక్తులందరికీ కూడా దర్శనమిచ్చేసి చాలా అద్భుతమైనటువంటి ఫలితాలను కొనసాగిస్తున్నాడు. ఇక్కడ సుమారు 120 సంవత్సరాల క్రితం వ్యవసాయ బావి ఒడ్డుపై స్వామివారు ఒక రాతి గుండుపై స్వయంగా వెలిశాడు. ఆ సమయంలో కొందరు దుష్టశక్తులు వచ్చేసి స్వామివారు కాదని చెప్పేసి కాళ్ళతో తన్నారు. అప్పటికప్పుడే ఆ యొక్క వ్యక్తి రక్తం కక్కి చనిపోయేటువంటి దాఖలాలు కూడా ఉన్నాయి. కాబట్టి ఈ స్వామివారిని స్వయంభూ అంటే స్వయంగా వెలిశాడు కాబట్టి స్వయంభూ అంటారు. అందరి యొక్క భక్తుల యొక్క మన్ననలు పొందుతున్నాడు.